स्तोत्रम्। लङ्कायां शाङ्करी देवी कामाक्षी काञ्चिकापुरे प्रद्युम्ने शृङ्खला देवी चामुण्डी क्रौञ्चपट्टणे अलम्पुरे जोगुलाम्बा श्रीशैले भ्रमराम्बिका कोल्हापुरे महालक्ष्मी मुहुर्ये एकवीरा उज्जयिन्यां महाकाली पीठिकायां पुरुहूतिका ओढ्यायां गिरिजा देवी माणिक्या दक्षवाटिके हरिक्षेत्रे कामरूपी प्रयागे माधवेश्वरी ज्वालायां वैष्णवी देवी गजामाङ्गल्यगौरिका वारणास्यां विशालाक्षी काश्मीरेषु सरस्वती अष्टादशसु पीठानि योगिनामपि दुर्लभम् सायङ्काले पठेन्नित्यं सर्वशत्रुविनाशनम्।